ॐ अस्य श्रीरुद्रचण्डी दशाक्षरी महामन्त्रस्य भैरव ऋषिः अनुष्टुप् छन्दः श्रीरुद्रचण्डी देवता ह्रीं बीजं स्वाहा शक्तिः ऐं कीलकं श्रीरुद्रचण्डी देवता प्रीत्यर्थे जपे विनियोगः। ह्रां अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रों मध्यमाभ्यां नमः। ह्रैं अनामिकाभ्यां नमः। ह्रौं कनिष्ठिकाभ्यां नमः।